श्रीरामोनिधिमन्थनोद्भव विषात् सन्दह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हलाहलाख्यं विषम् निःशङ्कं निजलीलया कबलयं लोकान् ररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहम् क्षीरालाभवशेन खिन्न मनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधि क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिम् मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिर्गत्ययः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गूढं द्रोणजयद्रथादिरथिकैः सैन्यं महत्कौरवम् दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्बोधयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः बालं शैवकुलोद्भवं परिहसत् स्वज्ञातिपक्षाकुलम् छिद्यन्तं तव मूर्धिपुष्पनिचयं धातुं समुद्यत्करम् दृष्ट्वा नम्यविरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरा पुरासुरभयादिन्द्रादिवृन्दारकेषु आरूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षण्यः कृपया समस्तविबुधान् जित्वा पुरारीं क्षणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः श्रौतस्मार्तपथात्पराङ्मुखमपि क्रोध्यन्महापातकम् विश्वाधीशममत्वमेव गतिरित्यालापवन्तं सकृत् रक्षण्यः करुणापयोनिधिरिति प्राप्तप्रसिद्धिः पुरा यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्यमान्यविबुधैर्वोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदी मा पूरयन् पावनी आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः।